वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। वाग्देव्याः शरणारविन्दे मदीय नमस्कारान् समर्पयामि। संस्कृतभारत्याः कार्यकर्तारः सर्वेषां कृते मदीय नमस्कारान् समर्पयामि। अद्य आरभ्य काव्यवर्गस्य पठनार्थं वयं सर्वे उद्युक्ताः। यदा दोर्भल् प्रभाकर शर्मा महोदयः रघुवंशस्य विषये प्रभाषणं कृतवान्, तदनन्तरं कार्यकर्तॄणां चिन्तनमासीत् एकस्य वा सर्गस्य अध्ययनं कुर्मः इति। मम सौभाग्यम् अस्ति एतेन व्याजेन एकवारं कालिदासस्य एकं सर्गं पठितुं पाठयितुम् अवकाशः लब्धः इति महान् आनन्दः अस्ति। यद्यपि बहूनि काव्यानि सन्ति, तन्मध्ये अत्यन्तं सरलं महाकाव्यम् अस्ति रघुवंशमहाकाव्यम्। अतः कालिदासस्य विषये वयं जानीमः, किन्तु यदा वयं तस्य महाकाव्यस्य पठनं कुर्मः तदा इतोपि सम्यक् ज्ञातुं शक्नुमः। अतः अस्मिन् सन्दर्भे रघुवंशमहाकाव्यं स्वीकृत्य तत्र चतुर्थसर्गस्य अध्ययनं कुर्मः इति चिन्तनम् अस्ति। अतः अद्य आरभ्य सप्ताहे एकदिनं वयं रघुवंश महाकाव्यस्य चतुर्थसर्गं पठामः। काव्यम् इत्युक्ते किम्? एकं सामान्यलक्षणम् अस्ति काव्यस्य। कवेः कर्म काव्यं, कविना यत् कृतं तद् काव्यम् इत्युच्यते। तद् काव्यं द्विविधं, श्रव्यकाव्यं दृश्यकाव्यम् इति। श्रव्यकाव्यं नाम श्रोतुं योग्यं काव्यं, दृश्यकाव्यं नाम द्रष्टुं योग्यं काव्यम्। इदानीम् आकाशवाणी अस्ति, कार्यक्रमाः सन्ति तत्र, किन्तु वयं श्रोतुमेव शक्नुमः, द्रष्टुं न शक्नुमः। तादृशमस्ति श्रव्यकाव्यं। दूरदर्शनमस्ति, कार्यक्रमान् वयं द्रष्टुं शक्नुमः किल? तादृशमस्ति दृश्यकाव्यम्। अतः प्रधानतया काव्यं द्विविधं, श्रव्यकाव्यं दृश्यकाव्यम् इति। पुनः यदा दृश्यकाव्यम् इति पश्यामः, रूपकाणि इति सन्ति। दशरूपकम् इत्यपि वदामः। सर्वाणि रूपकाणि उपरूपकाणि दृश्यकाव्य अन्तर्गतानि सन्ति। अन्यानि सर्वाणि काव्यानि श्रव्यकाव्यानि भवन्ति। अतः रूपकं नाम नाटकम् इत्यादिकं। सर्वाणि रूपकाणि दृश्यकाव्यान्तर्गतानि, अवशिष्टानि सर्वाणि श्रव्यकाव्यानि भवन्ति।
यदा श्रव्यकाव्यम् इति पश्यामः तत्र त्रिविधं भवति। लेखनदृष्ट्या पश्यामः त्रिविधं भवति। एकं तु श्लोकरूपेण लिखन्ति इति वदामः, तदेव पद्यम् इति वदामः। अतः पद्यकाव्यम् इति एकमस्ति, गद्यकाव्यम् इति अस्ति, मिश्रम् इति अस्ति। नाम गद्यं पद्यं द्वयं मिश्रितमस्ति, तत् मिश्रम् इति वदामः। तस्य अपरनाम अस्ति चम्पूकाव्यम् इति। गद्य पद्यमयी काचित् चम्पूरित्यभिधीयते इति वाक्यमस्ति। नाम गद्यं पद्यं द्वयं मिश्रितम् अस्ति, तस्य नाम चम्पू इति। अतः श्रव्यकाव्यस्य स्वरूपं पश्यामः, पद्यरूपं भवति अथवा गद्यरूपं भवति अथवा मिश्रं गद्यपद्य द्वयं मिश्रितं भवति। अतः पद्यकाव्यं गद्यकाव्यं चम्पूकाव्यम् इति श्रव्यकाव्यं त्रिविधं भवति। पुनः पद्यकाव्यं वयं स्वीकुर्मः, तत्र प्रभेदौ द्वौ भेदद्वयम् अस्ति। महाकाव्यं खण्डकाव्यम् इति। महाकाव्यं खण्डकाव्यम् इति भेदद्वयम् अस्ति। रघुवंशं कुमारसम्भवम् एतत् सर्वं महाकाव्यम् इति वदामः। खण्डकाव्यं मेघदूतं, ऋतुसंहारं, स्तोत्रग्रन्थाः सन्ति, सर्वं खण्डकाव्यम् इति वदामः। इदानीं रघुवंश पठनार्थं यदा गच्छामः, रघुवंश महाकाव्यं कुत्र आगच्छति? महाकाव्ये आगच्छति। अतः एव रघुवंश महाकाव्यम् इति वदामः। संस्कृत वाङ्मये बहूनि महाकाव्यानि सन्ति। तत्र पञ्चमहाकाव्यानि सुप्रसिद्धानि, अतः एव नाम अस्ति पञ्चमहाकाव्यानि इति। तमिळ् भाषायामपि ऐम्बरङ्काप्पियम् इति वदन्ति। नामकरणं समानमस्ति। त्यागराज कीर्तना मध्ये पश्यामः पञ्चरत्नकीर्तना इति। यद्यपि सर्वाणि रत्नानि एव, तथापि पञ्च बहु विशिष्टम् इति वदामः। एवमेव संस्कृतवाङ्मये बहूनि महाकाव्यानि सन्ति, सर्वाणि उत्कृष्टानि एव। तन्मध्ये इतोपि विशिष्टम् अस्ति, सर्वश्रेष्ठमस्ति इति पञ्चमहाकाव्यानि प्रसिद्धानि सन्ति। सामान्यं वयं जानीमः एव, कालिदास विरचित काव्यद्वयं रघुवंश कुमारसम्भवम् इति काव्यद्वयं, भारवेः किरातार्जुनीयं, माघस्य शिशुपालवधं, श्रीहर्षस्य नैषधीयचरितम्। एवं पञ्चमहाकाव्यानि सुप्रसिद्धानि। तत्र वयं रघुवंशमहाकाव्यस्य पठनार्थम् इदानीं सज्जाः सिद्धाः। नैषधम् इति वदामः, तत् शास्त्रकाव्यम् इत्येव वदन्ति। नैषधं विद्वदौषधम् इति उक्तिः प्रसिद्धा अस्ति।
कालिदासस्य विषये यदा पश्यामः, कालिदासः सुप्रसिद्धः, तस्य प्रशंसा दृष्ट्या एकः श्लोकः अस्ति, तत्र उपमा कालिदासस्य इति। नाम उपमालंकार प्रयोगे अत्यंत निपुणः कालिदासः इति। वस्तुतया पूर्ण श्लोकं पश्यामः, माघकवेः प्रशंसा अस्ति। दण्डिनः पदलालित्यं भारवेरर्थगौरवम् उपमा कालिदासस्य माघे सन्ति त्रयो गुणाः इति। दण्डी इति कविः दशकुमारचरितम् इति गद्यकाव्यं रचितवान्। तस्य वैशिष्ट्यं किं? पदलालित्यम्। अतः पदलालित्ये दण्डी अत्यंत निपुणः। भारवेः अर्थगौरवम्, गभीर अर्थयुक्त श्लोक रचनायाम् उत्कृष्टः श्रेष्ठः अस्ति भारवेः। अतः भारवेः अर्थगौरवम्। उपमालंकार प्रयोगे कालिदासः। अतः उपमा कालिदासस्य माघे सन्ति त्रयो गुणाः। माघकविः एतेषु विषयत्रयमस्ति किल, विषयेषु श्रेष्ठः एव। पदलालित्यम्, अर्थगौरवम्, अनन्तरम् उपमालङ्कारप्रयोगः। एवं त्रिषु अपि विषयेषु माघः श्रेष्ठः इति माघस्य प्रशंसा अस्ति। तस्मिन् सन्दर्भे कालिदासस्य विषये उक्तिः अस्ति, उपमा कालिदासस्य इति। अनन्तरम् एकः कविः कवीनां गणनां कर्तुम् इच्छति। श्रेष्ठ कवयः कति कवयः सन्ति इति। प्राचीनकाले कति कवयः आसन्, अहं गणनां करोमि इति अङ्गुलीम् उपयुज्य गणनां करोति। पुरा कवीनां गणना प्रसंगे कनिष्ठिकाधिष्ठित कालिदासा। कनिष्ठिका अस्ति, अस्माकं लघु अङ्गुली अस्ति किल, प्रथमं तदेव गणनानिमित्तं प्रथमं तदेव स्पर्शनं कुर्मः। अतः पुरा कवीनां गणना प्रसंगे संदर्भे कनिष्ठिकायाः स्पर्शनं कृतवान्। तत्र कालिदासस्य नाम उल्लेखनं कृतवान्, उच्चारणं कृतवान्। अनन्तरम् अग्रिम अङ्गुली अस्ति, तत्र नामधेयम् आवश्यकं। किमस्ति नाम इति अन्वेषणं कृतवान्। कालिदासतुल्यः, कालिदासेन तुल्यः अन्यः कविः नास्ति। अतः अग्रिम अङ्गुली अस्ति किल, अनामिका इति। अनामिका इति पदस्य अर्थः कः? न नामिका अनामिका इति। तत्र नाम एव नास्ति इति। एकं तु अङ्गुली एकं स्थापयामः किल, सा अङ्गुली एव अनामिका इति वदामः। तत्र कनिष्ठिका मध्ये कालिदास इति नाम उल्लेखनम् अभवत्, उच्चारणम् अभवत्। इदानीम् अनामिका निमित्तं नाम एव नास्ति। अतः कविः विशिष्टप्रयोगं करोति। अनामिका सार्थवती बभूव। तस्याः अङ्गुल्याः नाम यदस्ति तद् सार्थकम् अस्ति। केवलं नाम न, तत्र अर्थभरितम् अस्ति, नाम कवेः नाम नास्ति इति। एवं एतस्य श्लोकस्य तात्पर्यं किम्? अत्यन्त श्रेष्ठः महाकविः कालिदासः। अतः एव कविकुलगुरुः इति
वयं प्रशंसां कुर्मः। अस्माकं पूर्वजाः कविवराः प्रशंसां कृतवन्तः सन्ति। इतोपि एकः श्लोकः नीलकण्ठदीक्षितः इति तमिळ्नाडुराज्ये आसीत्। सः गंगावतरणं नाम एक महाकाव्यं लिखितवान्। काव्यस्य प्रारम्भे कालिदासस्य विषये सः एकं श्लोकं लिखितवान् अस्ति। कवितामफलद्वीटी कालिदासमुखेऽर्पिता पत्युर्मुखे तु सा गौर्याः परुषं निगमाक्षरम्। पार्वती देव्याः वीटी नाम ताम्बूलम् इत्यर्थः। ताम्बूलरसं पीतवान् अस्ति कालिदासः। तेन कारणेन देव्याः अनुग्रहेण कविता आगता। कविताम् अफलत् वीटी। वीटी कविताम् अफलत्, कालिदास मुखे अर्पिता। कालिदास मुखे अर्पिता वीटी कविताम् अफलत्। तः ताम्बूलरसेन, ताम्बूलं यत् अर्पितं कालिदासस्य मुखे तत् कवितारूपेण आगता। अनन्तरं सा गौरी किं करोति? पत्युः मुखेऽपि अर्पयति ताम्बूलं। तत् परुषं निगमाक्षरं, गूढार्थयुक्त वाङ्मयम् आगच्छति, वेदवाङ्मयम् इति वदामः। अतः अत्र कविः यद्यपि ईश्वरात्, ईश्वरमुखात् वेदः आगतः अस्ति, किन्तु परुषाक्षरमस्ति तत्र। किन्तु कालिदासस्य मुखे अर्पिता वीटी कवितारूपेण, सरल कवितारूपेण, सरसकवितारूपेण आगता इति वर्णितवान् अस्ति। तः कालिदासस्य काव्य सारल्यम् अत्र निवेदयति कविवरः नीलकण्ठदीक्षितः। इदानीं महाकाव्यम् इति पूर्वं दृष्टवन्तः किल? महाकाव्यम् इत्युक्ते किम् इति दृष्ट्वा अनन्तरं रघुवंशस्य विषये वयं पश्यामः। इदानीं भवन्तः द्रष्टुं शक्नुवन्ति महाकाव्यलक्षणम् इति। दण्डी इति कविः, सः काव्यादर्शं नाम एकं ग्रन्थं लिखितवान्। तत्र महाकाव्यलक्षणम् एवम् उक्तवान् अस्ति। एकवारं श्लोकं पठामि, अनन्तरं तस्य सारमपि वदामि। सर्गबन्धो महाकाव्यम् उच्यते तस्य लक्षणम्, आसीर्नमस्क्रिया वस्तु निर्देशो वापि तन्मुखम्। महाकाव्यस्य अन्य नाम अस्ति सर्गबन्धः इति। कारणं सर्वेषु महाकाव्येषु वयं द्रष्टुं शक्नुमः प्रथमसर्गः, द्वितीयसर्गः इति सर्ग इति नाम भवति। यथा भगवद्गीतायाम् अध्यायः इति अस्ति, एवं विभजनं, विभागः कथमस्ति? सर्गः इति अस्ति। अतः सर्गबन्धः इति महाकाव्यस्य अपरनाम अस्ति। अतः सर्गबन्धः महाकाव्यं सर्गबन्धः इति उच्यते। तस्य लक्षणमपि मया उच्यते इति दण्डीमहाशयः वदति। तत्र प्रारम्भः श्लोकः अस्ति, तस्य विवरणम्
आशीर् नमस्क्रिया वस्तु निर्देशो वापि तन्मुखम् आशीर्वाद रूपं नमस्क्रिया रूपं वस्तु निर्देश रूपम् इति मंगल श्लोकस्य स्वरूपम् अस्ति। एकं तु आशीर्वादः आशीर्वाद रूपेण भवति अथवा नमस्क्रिया वन्दनम् इदानीं वागर्थाविव सम्पृक्तौ इति जगतः पितरौ वन्दे इति वन्दनम् अतः नमस्क्रिया रूपम् अनन्तरं वस्तुनिर्देशो वापि वस्तुनिर्देशः इति कथावस्तुनिर्देशः अपि तत्र भवति। एवं तन्मुखं नाम तस्य काव्यस्य मुखं महाकाव्यस्य आरम्भं कथं भवेत् आशीर्वादरूपेण अथवा नमस्कार्यारूपेण अथवा वस्तुनिर्देशरूपेण भवितुमर्हति इति। यदि आरम्भः अस्ति तत्तु पूर्वं काव्यस्य मूलकथा आवश्यकी। कुतः कथा स्वीकर्तव्या कर्तव्या तद्वदति इतिहासकथोद्भूतम् इतरद्वा सदाश्रयम् इतिहासकथोद्भूतम् इतिहासात् रामायणात् अथवा महाभारतात् महाभारते अथवा रामायणे या कथा उक्ता ततः स्वीकृत्य काव्यरचनां कर्तुं शक्नुवन्ति। अतः मूलकथा रामायणस्य आश्रयेण अथवा महाभारतस्य आश्रयेण अथवा महापुराणानि सन्ति। एवं इतरत् वा इतिहासं विना अन्यत् इत्युक्ते महापुराणम् इत्यादिकम् अथवा अन्यत्, किन्तु मुख्यः अंशः अस्ति सदाश्रयम्। वस्तु तु कथावस्तु तु सद्वस्तु भवेत् इति। अतः इदानीं कथायाः चयनम् अभवत्। अनन्तरं कथायाः नायकः आवश्यकः। तत्र चतुर्विधनायकाः सन्ति, किन्तु तद्वारा यदा काव्यरचनां करोति काव्यं लिखति तस्य फलं किम्? पुरुषार्थचतुष्टयम् इति वदामः। तस्य विषये पठितॄणाम् अवगमनं भवेत्। चतुर्वर्गफलोपेतं चतुरोदात्तनायकम्। चतुर्वर्गफलोपेतं चतुर्वर्गफलं नाम पुरुषार्थचतुष्टयं धर्म अर्थ काम मोक्ष इति पुरुषार्थचतुष्टयमस्ति। तद्युक्तं धर्मः इत्युक्ते कः, अर्थः इत्युक्ते कः, एवं मोक्षः इत्युक्ते कः, कामः इत्युक्ते कः, एतस्मिन् विषये विचारः भवेत्। अनन्तरम् एकः नायकः भवति। अतः चतुरोदात्तनायकम्। संस्कृतवाङ्मये धीरोदात्तः, धीरोद्धतः, धीरललितः, धीरशान्तः इति चतुर्विध नायकाः सन्ति। तेषु एकः काव्यस्य नायकः भवितुम् अर्हति। अनन्तरं तस्य वर्णनं बहुविध वर्णनम् आवश्यकं। तदा एव किं भवति? रसकरं भवति। अतः केषां वर्णनम् इति एक आवलिं दत्तवान् अस्ति। नगर अर्णव शैल ऋतु चन्द्र अर्क उदय वर्णनैः। नगर अर्णव शैल ऋतु चन्द्रार्कोदय वर्णनैः। नगरस्य वर्णनम्, अर्णवः नाम समुद्रः, समुद्रस्य वर्णनं, शैलः नाम पर्वतः, पर्वतवर्णनम्, अनन्तरं ऋतुः, ऋतूनां वर्णनं, चन्द्र उदयः, सूर्य अर्कः नाम सूर्यः, सूर्योदयः, अनन्तरम् उद्यानसलिलक्रीडा, उद्यानानां वर्णनं, उद्यानेषु क्रीडा, एवं सलिलक्रीडा जलक्रीडा, अनन्तरं मधुपान रथ अत्र द्वितीय अक्षरमस्ति, रथो प्रथम अक्षरं रथोत्सवैः। बहुविध उत्सवाः, उत्सवानां विवरणं वर्णनं भवेत्। अनन्तरं विप्रलम्भैः विवाहैश्च
कुमारोदय वर्णनैः। नायकः अस्ति, नायिका अस्ति, द्वयोर्मध्ये किञ्चित् विभागः अस्ति, अनन्तरं पुनः योगः अस्ति, विवाहः अस्ति, अनन्तरं सन्तानप्राप्तिः एवं विप्रलम्भैः विवाहैश्च कुमारोदय वर्णनम्। अनन्तरं मन्त्रदूत प्रयाणादि नायकाभ्युदयैः अपि। नायकस्य अभ्युदय निमित्तं मन्त्रः नाम मन्त्रालोचनम् इति वदामः, दूतः, अनन्तरं प्रयाणं, दिग्विजयं, यात्रा इत्यादिकम्, अजी नाम युद्धम्। अनन्तरम् एतत् सर्वं किमर्थं? नायक अभ्युदयः, नायकस्य अभ्युदय निमित्तं, तस्य प्रतापस्य प्रतिष्ठापनार्थम् एतत् सर्वम् आवश्यकं भवति। अनन्तरं यदा एतेषां वर्णनं करोति तदा तत्र अलङ्काराणां प्रयोगः करणीयः। अलङ्कृतमसंक्षिप्तं रसभावनिरन्तरम्। अलङ्कृतं शब्दालङ्कारः अर्थालङ्कारः इति अस्ति। शब्दालङ्काराणां नियुक्तिः प्रयोगः एवं अर्थालङ्काराणां प्रयोगः अपि करणीयः, किन्तु बहु विस्तारः न करणीयः। असंक्षिप्तम्, अतः द्विविधमपि अस्ति, बहु संक्षिप्तमपि मा भवतु, अतिविस्तीर्णः अपि मा भवतु इति। अलङ्कृतम् असंक्षिप्तं रसभावनिरन्तरं, केवलम् अलङ्कारः इति न, तद्वारा बहुविधभावानां प्रयोगः, भाव आविष्कारः, भावानां मिश्रणेन एव रस निष्पत्तिः भवति। अतः रसभावनिरन्तरं काव्येषु आरम्भतः अन्तिमपर्यन्तं बहुविधभावाः बहुविधरसाः तत्र वक्तव्याः इति। नाम केवलं नाम न, तस्य वर्णनरूपेण शास्त्रे कथं भाव आविष्कारः भवेत्, कथं रसानां निष्पत्तिः भवेत् इति अस्ति, तदनुगुणं श्लोकरचना करणीया इति। सर्गैः अनतिविस्तीर्णैः बहु दीर्घरूपेण महाकाव्यस्य लेखनं न करणीयम् इति। अनन्तरं श्रव्यवृत्तैः, वृत्तं रमणीयं भवेत्, श्रोतुं बहु रमणीयं भवेत्, तादृशं भवेत्। अनन्तरं व्याकरणदृष्ट्या शुद्धता अपि भवेत्, सुसन्धिभिः, तत्र सन्धि इत्यादिकमपि भवेत्। अनन्तरं सर्वत्र भिन्नवृत्तान्तैः उपेतं लोकरञ्जकम्। यद्यपि काव्ये श्रव्यवृत्तैः इति पूर्वमुक्तम्, इदानीं पुनः वदति, प्रतिसर्गं यदा पश्यामः आरम्भे एकं वृत्तं भवति, अन्तिमे वृत्तपरिवर्तनं करोति। अत्र सर्वत्र भिन्नवृत्तान्तैः, प्रतिसर्गं भिन्नभिन्नवृत्तं भवति, तत्रापि सर्गान्ते पुनः वृत्तस्य परिवर्तनं भवति। अनन्तरम् एतादृशं यत् काव्यमस्ति लोकरञ्जकं जनरञ्जकं भवति, जनानाम् आस्वादनार्थं भवति तत् काव्यं। तादृशं काव्यं कल्पान्तरस्थायी जायते सदलङ्कृते। तादृश अर्थभरित रसयुक्त अलङ्कारयुक्त काव्यं कल्पकाल पर्यन्तं, नाम यावत् पर्यन्तं लोकः अस्ति, विश्वमस्ति, तावत् पर्यन्तं काव्यं भवति। एवं संस्कृतवाङ्मये महाकाव्यस्य लक्षणम् उक्तवान् अस्ति। एतस्य लक्षणस्य सम्पूर्ण यदा परिशीलनं कुर्मः रघुवंशमहाकाव्येपि अस्ति। इदानीं
साक्षात् रघुवंश चतुर्थ सर्ग श्लोक पठन पूर्वम् इतोपि एकः विषयः काव्य विषये वक्तुम् इच्छामि। भवन्तः जानन्ति एव आदिशङ्कराचार्यः उक्तवान् अस्ति, शिवस्य पुरतः स्थित्वा हे गौरीपते मम कन्यकां त्वं गृहाण इति। मम कन्यकां, सः तु सन्यासी, तस्य पुत्री कथं भवेत्? नाम कविता नाम कन्यका, कविता एव कन्यका। अहं कवितारूपेण यत् भक्त्या अर्पणं करोमि तत् भवान् स्वीकरोतु इति। कन्यकायाः विषये वयं जानीमः, एकैकस्य गृहस्थस्य पुत्री अस्ति, सा जीवितरूपा अस्ति, तस्य गृहस्थस्य जीवनम् इति वदामः, लैफ् इति वदामः, सा भवति। तादृश प्रामुख्यमस्ति, अतः कन्यका इति उक्तवान्। अनन्तरं कविता नाम कन्यका इति। अस्मिन् सन्दर्भे आदिशङ्कराचार्यः काव्यस्य स्वरूपम् अथवा कवितायाः रूपम्, उत्कृष्टकविता कथं भवेत्, कदा उत्कृष्टता तत्र भवति, तदर्थं सः कवितायां विद्यमान अंशान् वदति, उत्कृष्टान् अंशान् वदति। शिवानन्दलहरी नाम स्तोत्रग्रन्थः अस्ति, तत्र एषः श्लोकः अस्ति। सर्वालङ्कारयुक्तां सरलपदयुतां साधुवृत्तां सुवर्णां सद्भिः संस्तूयमानां सरसगुणयुतां लक्षितां लक्षणाढ्याम् उद्यद्भूषा विशेषाम् उपगत विनयां द्योतमानार्थरेखां कल्याणीं देवगौरी प्रिय मम कविता कन्यकां त्वं गृहाण। यदा कवितायाम् अलङ्कारः भवेत्, सरलपदानि भवेयुः, वृत्तं भवेत्, पंडितैः विद्वज्जनैः स्तूयमाना भवेत् कविता। अनन्तरं गुणः भवेत्, रसः भवेत्। एवं लक्षणमिदस्ति काव्यस्य अथवा कवितायाः, सर्वविधलक्षणयुक्ता भवेत् इति उक्तवान्। तादृश सर्वविधलक्षणयुक्तम् अस्ति रघुवंशमहाकाव्यं। तस्य काव्यस्य पठनरताः वयम्। अद्य रघुवंशमहाकाव्यस्य चतुर्थसर्गस्य पठनं कुर्मः। तद् पूर्वं प्रथम द्वितीय तृतीय सर्गेषु किं वर्णितमस्ति इति किञ्चित् मात्रेण दृष्ट्वा अनन्तरं चतुर्थसर्गं प्रति आगच्छामः। प्रथमसर्गे दिलीपमहाराजस्य राज्यपरिपालनवर्णनं कृतवान् अस्ति। सन्ततेः अभावात् दुःखितः दिलीपः पत्न्या सुदक्षिणया सह गुरोः आश्रमं गच्छति। गुरुं दृष्ट्वा वसिष्ठस्य अनुग्रहेण वसिष्ठेन यदुक्तं, सन्ततेः अभावस्य कारणं तद् ज्ञात्वा तस्य परिहारः अपि गुरुणा उक्तं। तत् श्रुत्वा सः परिहारं करोति। द्वितीय सर्गे परिहारः कः?
वसिष्ठस्य आश्रमे नंदिनी नाम धेनुः अस्ति। तस्याः परिपालनं परिपोषणं तस्य कार्यम्। अतः प्रतिदिनं नंदिन्याः परिपोषणार्थं प्रातः सः वनं गच्छति, अनन्तरं सायंकाले पुनः आश्रमम् आगच्छति। एकं दिनं नंदिन्याः उपरि एकः सिंहः आक्रमणं करोति। तदा सिंहस्य वधनिमित्तं प्रयत्नं करोति, किन्तु सिंहः वदति अहं शिवस्य सेवकः अस्मि, शिवेन प्रेषितः अस्मि इति। तदा सिंहस्य दिलीपस्य द्वयोर्मध्ये विवादः चलति। अन्तिमे दिलीपः नंदिन्याः रक्षणार्थं स्वकीयं जीवनं त्यक्तुं सिद्धः अभवत्। तदा नंदिन्याः अनुग्रहेण सः सन्ततिः, तस्य पुत्रः सन्ततिः भवेत् इति अनुग्रहं प्राप्तवान्। तृतीय सर्गे रघोः जननम्, अनन्तरं रघोः विद्याभ्यासः, अनन्तरं कुमारः जातः, युवराजः जातः इति। तस्मिन् सन्दर्भे दिलीपः अश्वमेधयागं करोति। तत्र अश्वस्य रक्षणं करणीयमिति नियमः, किन्तु झटिति इन्द्रः अश्वं नयति। तदन्विष्य गच्छति रघुः। अनन्तरं ततः आनीय इन्द्रवशात् अश्वम् आनीय यागस्य पूर्तिं करोति। अनन्तरं दिलीपः वार्धक्यवशात् तस्य दायित्वं पूर्णं रघोः कृते ददाति। तदेव चतुर्थसर्गस्य प्रारम्भः अस्ति। इदानीं प्रथमः श्लोकः अस्ति। स राज्यं गुरुणा दत्तं प्रतिपद्याधिकं बभौ दिनान्ते निहितं तेजः सवित्रेव हुताशनः। पदच्छेदं वयं कुर्मः। सः श्लोके स इति अस्ति, पदच्छेदं यदा करोति सः इति भवति। राज्यं गुरुणा दत्तं प्रतिपद्य अधिकं बभौ दिनान्ते निहितं तेजः सवित्रा इव हुताशनः। इदानीं पदविभागः कृतः अस्ति। इदानीं तस्य अर्थः कः? इति पश्यामः। तस्मिन् सन्दर्भे यदा अन्वयं कुर्मः, अन्वयस्य एकः क्रमः अस्ति, वयं जानीमः एव। क्रियापदं श्लोके किं किं क्रियापदम् अस्ति इति पश्यामः। एकं तु दत्तम् इति एकमस्ति, अनन्तरं बभौ इति एकमस्ति, निहितम् इति अस्ति। एतत् सर्वं क्रियापदमस्ति। एकं क्रियापदं स्वीकुर्मः, एकं वाक्यं भवति। दत्तम् इति अस्ति। किं दत्तं? तस्य कर्ता कः? राज्यं दत्तं। राज्यं दत्तं। यदा दत्तम् इति अस्ति, सामान्यं कर्मणि प्रयोगः भवति। राज्यं दत्तं।
केन दत्तं गुरुणा दत्तं गुरुणा दत्तम् इति राज्यं गुरुणा दत्तम् अस्तु अनन्तरं बभौ सः बभौ कः बभौ सः बभौ अत्र अस्मिन् सन्दर्भे प्रसंगे सः इत्युक्ते रघुः इति रघुः बभौ कथम् अधिकं बभौ बभौ नाम शोभते स्म शोभमानः आसीत् अधिकं शोभमानः आसीत् रघुः सः रघुः अधिकम् अत्यधिकं शोभमानः आसीत् कदा प्रतिपद्य नाम स्वीकृत्य एकः ददाति अन्यः स्वीकरोति इदानीं कः दत्तवान् गुरुः अत्र पिता इत्यर्थः पित्रा दत्तं राज्यं दिलीपेन दत्तं राज्यम् अस्ति तत् राज्यं सः स्वीकृतवान् इदानीं दायित्वं स्वीकृतवान् इदानीं युवराजः आसीत् पूर्वम् इदानीं महाराजः तस्य पट्टाभिषेकः इत्यर्थः रघुमहाराजस्य पट्टाभिषेकः तस्मिन् सन्दर्भे पिता दिलीपः किं करोति तस्य दायित्वं राज्यपरिपालन दायित्वं रघुमहाराजस्य कृते ददाति अतः रघुमहाराजः इदानीं किं करोति प्रतिपद्य तत् स्वीकृत्य इत्यर्थः यदा स्वीकृतवान् तेन कारणेन इदानीम् अधिकं बभौ नाम पूर्वमपि शोभमानः आसीत् जाज्वल्यमानः तस्य प्रतापः अधिकः आसीत् एव किन्तु इदानीं पूर्णतया तस्य कृते दायित्वं दत्तमिति कारणेन पूर्णरूपेण सः महाराजः इति स्थानं प्राप्तवान् इति कारणेन तस्य शोभा अधिका जाता अधिकं बभौ तस्य महत्त्वम् अधिकम् अभवत् इत्यर्थः पूर्वमपि महत्त्वपूर्णः रघुः इदानीं दिलीपः तस्य कृते राज्यं दत्तवान् इतः परं भवानेव परिपालनं करोतु इति तदा तस्य प्रतापः इतोपि वर्धितः अतः सः अधिकं शोभमानः आसीत् तः सः गुरुणा दत्तं राज्यं प्रतिपद्य स्वीकृत्य अधिकं बभौ इति सर्वथा कविः किं करोति स्वविचारं यदा वदति स्वविचारस्य दृढीकरणार्थं पठितॄणां काव्यरसिकानां मनसि सः विचारः सम्यक् प्रतिष्ठितः भवेत् तदर्थम् अलङ्काराणाम् उपयोगं करोति अयं महाकाव्यलक्षणे दृष्टवन्तः एव सदलङ्कृति अलङ्कृतम् इति पदद्वयम् अतः अत्र कालिदासः स्वविचारम् उक्तवान् किन्तु स्वविचारम् इतोपि स्पष्टतया वक्तुं नाम तस्य विचारस्य अवगमनं सम्यक् भवेत् तदर्थम् एकम् उदाहरणं ददाति अत्र उपमालङ्कारः अस्ति उपमा कालिदासस्य किल अतः चतुर्थसर्गे प्रथमश्लोके अपि उपमालङ्कारः अस्ति इदानीम् उदाहरणं किम् इति पश्यामः दिनान्ते निहितं तेजः सवित्रेव हुताशनः दिनान्ते निहितं तेजः सवित्रा इव
हुताशनः। हुताशनः नाम अग्निः इत्यर्थः। हुताशनः अग्निः। सविता नाम सूर्यः, सवित्रा तृतीया विभक्तिः अस्ति। तेजः दिनान्ते सायंकाले इत्यर्थः। हुताशनः बभौ अधिकं बभौ। इदानीं पूर्वं सः अधिकं बभौ नाम रघुमहाराजः अधिकं बभौ इति दृष्टवन्तः। इदानीं हुताशनः अधिकं बभौ। अग्नेः स्वभावः कः? सः तेजस्वी अस्ति, तस्य तेजः अस्ति एव, प्रकाशः अस्ति, अतः प्रकाशवान् अस्ति, तेजोमयः अस्ति अग्निः स्वभावेन। इदानीं सायंकाले सूर्यः स्वशक्तिं अग्नेः कृते ददाति, अतः इदानीं अग्निः स्वभावेन प्रकाशयुक्तः, इदानीं सूर्यः अपि प्रकाशं स्वशक्तिं दत्तवान्, अतः अधिकं जाज्वल्यमानः अस्ति, अधिकतया जाज्वल्यमानः अस्ति अग्निः। अतः सवित्रा निहितं तेजः। निहितं किं निहितं? तेजः निहितं केन? सवित्रा। सवित्रा निहितं तेजः। कुत्र कदा निहितं? दिनान्ते। दिनान्ते निहितं। दिने दिने अत्यंत प्रकाशयुक्तः अस्ति सूर्यः, सायंकाले स्वशक्तिम् अग्नौ सः स्थापयति इति। अतः सायंकाले दिनान्ते हुताशनः अग्निः सवित्रा निहितं तेजः प्रतिपद्य स्वीकृत्य अधिकं बभौ, अधिकतया जाज्वल्यमानः अभवत् इति। अत्र यदा कविः वदति, अस्माकं मनसि कदा कथं सूर्यः अग्नौ स्वशक्तिं ददाति इत्यादिकं प्रमाणं किम्? प्रमाणं विना श्रेष्ठाः कवयः काव्यं न रचयन्ति। सप्रमाणम् एव ते रचयन्ति। प्रमाणं नाम अत्र शास्त्रप्रमाणं, केवलं सामान्यं न। शास्त्रे यद् उक्तं, श्रुतिग्रन्थेषु स्मृतिग्रन्थेषु यद् उक्तं, तदाधारेण एव काव्येषु ते प्रयोगं कुर्वन्ति। अत्र कविः उक्तवान् अस्ति, सवित्रा निहितं तेजः इति। नाम अग्नौ तेजः निहितं, सवित्रा निहितं। तदर्थं प्रमाणं किम्? तत्र श्रुति प्रमाणवाक्यानि सन्ति। सौरं तेजः सायमग्निं संक्रमते, आदित्यो वा अस्तं यन्नग्निम् अनुप्रविशति, अग्निं वा आदित्यः सायं प्रविशति। आदित्यः सायं अग्निं प्रविशति, आदित्यः अस्तं अग्निं अनुप्रविशति, सौरं तेजः सायं अग्निं संक्रमते। समान अर्थः। एतानि वाक्यानि श्रुति वाक्यानि आधारीकृत्य कालिदासः अत्र उक्तवान् अस्ति, निहितं तेजः
सवित्रा निहितं तेजः इति। कुत्र? अग्नौ निहितम्। अतः यदा अग्निः सूर्यस्य शक्तिं प्राप्नोति तदा पूर्वमेव शक्तियुक्तः प्रकाशयुक्तः इदानीम् अग्निः अधिकतया शोभमानः प्रकाशमानः अस्ति। तदेव इदानीं कालिदासः उक्तवान् अस्ति, दिनान्ते निहितं तेजः सवित्रेव हुताशनः। अत्र उपमालङ्कारस्य प्रयोगं कृतवान् अस्ति। अस्मिन् श्लोके अनुष्ठुप् छन्दः इति छन्दस् अस्ति। सामान्यं चतुर्थ सर्गे अधिकतया अनुष्ठुप् श्लोकाः एव सन्ति। अन्तिमे एव वृत्तपरिवर्तनं करोति लक्षणम् अनुसृत्य, काव्य महाकाव्य लक्षणम् अनुसृत्य तत्र भिन्नवृत्तं भवति। यदा अलङ्कारः उपमालङ्कारः इति वदामः तत्र अंशचतुष्टयं भवति। उपमेयम्, उपमानं, सादृश्यम्, उपमावाचकम् इति। उपमेयं नाम कविः यं विषयं वक्तुम् इच्छति सः विषयः, तदर्थं यद् उदाहरणं ददाति तदेव उपमानम् इति वदामः। उपमान उपमेययोः मध्ये समान अंशः यः अस्ति तदेव सादृश्यम् इति वदामः। अत्र उपमालङ्कारः अस्ति इति सूचयितुं वाचकं भवति उपमावाचकं। सामान्यतया इव इति भवति अथवा यथा तथा इति भवति। अत्र इव इति वाचकम् अस्ति। अत्र रघुः उपमेयमस्ति, तस्य विषये एव वर्णयति कालिदासः। अतः रघुः, रघुमहाराजः उपमेयमस्ति। उपमानरूपेण हुताशनः अस्ति। अनन्तरं सादृश्यं किम्? अधिकं बभौ, तदेव सादृश्यम् अस्ति। रघुः अधिकं बभौ, हुताशनः अधिकं भवौ इति। अनन्तरं तस्य समर्थनदृष्ट्या अन्य पदानि सन्ति। राज्यं प्राप्य, किं प्राप्य अधिकं बभौ रघुः? गुरुणा दत्तं राज्यं प्रतिपद्य सः अधिकं बभौ। हुताशनः केन कारणेन अधिकं बभौ? सवित्रा निहितं तेजः, तेन अधिकं बभौ। एवं सादृश्यमस्ति। अनन्तरम् उपमावाचकम् इव अस्ति। अतः अस्मिन् श्लोके पूर्णोपमा इति वदामः उपमालङ्कारः अस्ति। अतः उपमा कालिदासस्य इति यद् वाक्यमस्ति, या उक्तिः अस्ति, सा उक्तिः अत्र स्पष्टतया निरूपिता अस्ति। एवं अन्य सन्दर्भेषु अपि यत्र यत्र उपमालङ्कारः आगच्छति तस्य विवरणसहितं वयं पश्यामः। एवं अहं चिन्तितवान् अस्मि, अद्य प्रथमः वर्गः इति कारणेन उपोद्घातरूपेण काव्यविषये उक्तवान्। अनन्तरम् अद्य प्रथमश्लोकस्य विवरणं दृष्टवन्तः। एवं प्रतिवर्गं सामान्यतया श्लोकद्वयं वा त्रयं वा भवति। श्लोकः, पदविभागः, अनन्तरम् अन्वयः। यदि अलङ्कारः अस्ति तत्र अलङ्कारविषये वयं पश्यामः। अनेन क्रमेण अस्माकं वर्गः भवति। सामान्यं सन्देहः इत्यादिकं चेत् वयं सर्वं लिखित्वा स्थापयामः। पृथक् एकस्मिन् वर्गे सन्देहनिवारणवर्गः इति एकः वर्गः भवति। अतः प्रथमं किञ्चित् पठनं कुर्मः। भवन्तः यदा यदा संशयः अस्ति तत्सर्वं लिखन्तु। संशयनिवारणवर्गः अग्रे भविष्यति। एवं अद्य
रघुवंश चतुर्थ सर्गे प्रथमः श्लोकः अस्माभिः दृष्टः। किञ्चित् मात्रेण अवलोकनं कृतवन्तः। अस्य श्लोकस्य पठनं पुनः अग्रिमवर्गे कृत्वा अनन्तरम् अन्यश्लोकानामपि अध्ययनं कुर्मः। सर्वेषां कृते मदीय सन्तोषान् प्रकटयामि। महान् सन्तोषः। समयः अपि समाप्तः। अतः पुनः सर्वेषां कृते मदीय नमस्कारान् निवेद्य विरमामि। वदतु संस्कृतं, जयतु भारतं। नमस्कारः।